श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। दशकं 42 शकटासुरनिग्रहं। कदापि जन्मर्क्षदिने तव प्रभो निमन्त्रितज्ञातिवधूमहीसुराः महानसस्त्वां सविधे निधाय सा महानसादौ ववृते व्रजेश्वरी। ततो भवत्राणनियुक्तबालकप्रभीति सङ्क्रन्दनसङ्कुलारवैः विमिश्रमश्राविभवत्समीपतः परिस्फुटद्दारुचटच्चटारवः। ततस्तदाकर्णनसम्भ्रमश्रमप्रकम्बिवक्षोजभरा व्रजाङ्गनाः भवन्तम् अन्तर्ददृशुः समन्ततः विनिष्पतद्दारुणदारुमध्यगम्। शिशोरहो किमभूत् इति द्रुतं प्रधाव्यनन्दः पशुपाश्च भूसुराः भवन्तमालोक्य यशोदया धृतं समाश्वसन् अश्रुजलार्द्रलोचनाः। कस्को कौतस्कुत एष विस्मयो विसङ्कटं यच्चकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका दत्तकरास्त्वदीक्षकाः। कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगात् इतीशते पालकबालका जगुः। भिया तदा किञ्चिदजानताम् इदं कुमारकाणाम् अतिदुर्घटं वचः भवत्प्रभावा विदुरैरितीरितं मनागिवाशङ्क्यत दृष्टपूतनैः। प्रवालताम्रं किमिदं पदं क्षतं सरोजरम्यौनुकरौ विरोजितौ इति प्रसर्पत्करुणातरङ्गिताः त्वदङ्गमापस्पृशुरङ्गनाजनाः। अये सुतं देहि जगत्पतेः कृपातरङ्गपातात् परिपातमद्य मे इति स्म संगृह्य पिता त्वदङ्गकं मुहुर्मुहुश्लिष्यति जातकण्टकः। अनोनिलीनः किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवम्। प्रपूजितैस्तत्र ततो द्विजादिभिः विशेषतो लम्भितमङ्गलाशिषः व्रजन्निजैर्बाल्यरसैर्विमोहयन् मरुत्पुराधीशरुजां जहीहि मे। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। श्रीहरये नमः।